श्रीगुरुभ्यो नमः। तत्र इतः पूर्वं पञ्चदशमे सूत्रे किञ्चित् व्याख्यातं। तदनन्तरम् अधुना षोडशं सूत्रं व्याख्यातुं प्रवर्तते वृत्तिकारः। पूर्वं तावत् ज्ञानकार्यं बाह्यवस्तु ज्ञानकार्यं न भवति इत्युक्तम्। ज्ञानकार्यं न बाह्यपदार्थः ज्ञानकार्यं न भवति इत्युक्तम्। तत्र ज्ञान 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 ज्ञानस्य अर्थकारणत्वं नास्ति। बाह्यार्थः यः कोऽपि पदार्थः स ज्ञानेन निर्मितं नास्ति इति बौद्धवादः निराकृतः। परन्तु ज्ञानस्य प्रकाशकत्वम् अङ्गीकृतम्। अर्थात् अर्थप्रकाशकत्वम्, अर्थजनकत्वं नाङ्गीकृतम्। पदार्थाः अर्थे ज्ञानेन न सृज्यन्ते, अपि तु ज्ञानेन गृह्यन्ते। अर्थात् घटः यदा निष्पन्नः, मृदा स्वकारणेन निष्पन्नः यदा घटः, तं घटं ज्ञानं गृह्णाति, विषयीकरोति। एवञ्च विषयीकरणस्वभावः, प्रकाशकत्वस्वभावः ज्ञानस्य अङ्गीकृतः। तद्विषये इदानीं पृच्छति। यद्देवं ज्ञानं चेत् प्रकाशकत्वात् ग्रहणस्वभावम्, अर्थात् ज्ञानं विषयीकरोति। यद्यपि अयं घटः इति ज्ञानेन घटः न सृज्यते, घटस्य सृष्टिर्न भवति, अपितु मृदा सृष्टस्य घटस्य ग्रहणं तु भवति ज्ञानस्य प्रकाशकत्वात्। ज्ञानं चेत् प्रकाशकं ग्रहणस्वभावम्। अर्थः किं भवति? प्रकाश्यः। एवञ्च अर्थः प्रकाश्यः अर्थात् ग्राह्यः। घटः ग्राह्यः, ज्ञानं ग्राहकं, चित्तवृत्तिः ग्राहिका इति परस्परं तेषां स्वभावः यदि निश्चितः, तर्हि ज्ञानं युगपदेव सर्वान् अर्थान् किमर्थं न गृह्णाति। यथा च लोके तावत् ये विद्यमानाः पदार्थाः ते सर्वे ग्राह्याः, ग्राह्यस्वभावाः भवन्ति। अर्थात् कस्यचित् ग्रहणस्य विषयीभूताः ते तिष्ठन्ति। ग्राहकीभूतं ग्राहकं सत् यज्ञानं तत् ग्रहणस्वभावं भवति। अर्थात् सर्वान् पदार्थान् ग्रहीतुं शक्नोति, तस्य स्वभावः एव तादृशः। यथा सूर्यप्रकाशकः सर्वानपि पदार्थं युगपदेव प्रकाशयति। सूर्यस्य प्रकाशः प्रकाशकत्वात् एकमपि पदार्थं अत्यक्त्वा सर्वानपि पदार्थान् युगपदेव प्रकाशयति। तथा ग्राहकं ज्ञानं सर्वान् अर्थान् युगपदेव कथं न गृह्णाति इति शंका। एवञ्च मनसः सर्वार्थग्रहणशक्तिः कुत्र गच्छति? तर्हि सर्वार्थं गृह्णीयात् इति चेत् तत्र वदति न स्मरति च इत्याशंकां परिहर्तुमाह। तर्हि स्मरत्यपि, तस्य स्मरणशक्तिरपि स्यात्। न स्मरति च, कथं न स्मरति? अर्थान् यदि गृहीतान् अर्थान् युगपदेव कथं न स्मरति चित्तम्? एतत्तु प्रश्नः सम्भवत्येव। यतः यदि भवतां मते चित्तं ग्राहकम् इति कथयति, सर्वान् अर्थान् युगपदेव ग्राहयेत्।
इति प्रश्नः भवति चेत् तत् आशङ्कां परिहर्तुमाह तदुपरागापेक्षित्वात् चित्तस्य वा वस्तु तज्ज्ञाता ज्ञातम्। यद्यपि वस्तु ग्राह्यस्वभावं चित्तं ग्रहणस्वभावं तथापि मध्ये तयोः ग्रहणस्वभावत्वेपि ग्राह्यस्वभावत्वेपि ज्ञानार्थयोर्मध्ये तदुपरागरूपः सम्बन्धः कश्चित् अपेक्षितः। अर्थग्रहणाय केवलं चित्तं ग्राहकम् अर्थः ग्राह्यः इत्येव तावता अर्थस्य ग्रहणं न भवति, अपितु चित्तेन सह अर्थसम्बन्धः अपेक्षितः। चित्तेन सह अर्थसम्बन्धः कथं भवति इत्युक्ते इन्द्रियेण चित्ते ग्राह्याकारसम्बन्धः ग्राह्याकारः समर्प्यते। अर्थात् एवं भवति, बाह्यं वस्तु बहिरस्ति, बाह्यवस्तुनः यः आकारः तम् आकारम् इन्द्रियम् अंतःकरणे समर्पयति। अर्थात इंद्रियं बाह्याकारं बाह्यवस्तुनः आकारं गृहीत्वा इंद्रिये समर्पयति, चित्ते समर्पयति। एवञ्च इन्द्रियद्वारा अर्थस्य उपरागः चित्ते भवति। यावत्पर्यन्तम् इन्द्रियद्वारा अर्थोपरागः चित्ते न भवति, ग्रहणस्वभावत्वेपि चित्तस्य अर्थग्रहणं न भवति। यथा बहिः कश्चित् घटः अस्ति, मम इन्द्रियं नेत्रम् अर्थात् चक्षुः, नेत्रं यदा उन्मीलितं निमीलितं तदानीं चक्षुः कार्यं न करोति। एवञ्च चित्तं ग्रहणस्वभावं, चित्तं ग्रहीतुं शक्नोति, बहिः विद्यमानः अर्थः ग्राह्यस्वभावः, तथापि इन्द्रियद्वारा यावत्पर्यन्तम् अर्थसम्बन्धो न भवति, सम्बद्धस्य अर्थस्य आकारः इन्द्रियद्वारा चित्ते न समर्प्यते, तावत्पर्यन्तं चित्तस्य अर्थोपरागः न जातः। यदा च अर्थोपरागः जातः तदानीम् एतां सामग्रीम् अवलम्ब्य सहकारिकारणवशात् चित्तं ग्रहणस्वभावमेव अर्थं गृह्णाति। अयं क्रमः, इयं प्रक्रिया अंगीकृता। एवञ्च केवलं कारणमात्रेण कार्यं न जायते, अपितु कारणसामग्रीबलात्। सामग्री नाम अन्य सहकारी कारण समुदायः यदा भवति तदानीमेव कारणं कार्यं जनयति। तस्मात् अर्थोपरागस्य अपेक्षितत्वात् चित्तस्य वस्तु ज्ञातं भवति अर्थोपरागकाले एव। यदा च अर्थोपरागः चित्ते न भवति, अर्थात् मया कदाचित् दूरे शब्दः उत्पन्नः, तस्य शब्दस्य ग्रहणम् इन्द्रियेण श्रोत्रेन्द्रिये न जातं, तदा श्रोत्रेन्द्रियद्वारा शब्दः मनसि न समर्पितः इत्यतः अर्थोपरागः न जातः, तेन मम शब्दग्रहणं न जातं। ग्रहणमस्ति, परन्तु अर्थोपरागाभावात् चित्ते तस्य अर्थस्य स्फुरणं न भवति इत्यर्थः। एवञ्च अयमर्थः सर्वः पदार्थः आत्मलाभे चित्तं सामग्रीम् अपेक्षते। सर्वोऽपि बाह्यः अर्थः तस्य ग्रहणाय चित्तम् अपेक्षते। चित्तञ्च नीलादिज्ञानम् उपजायमानम् इन्द्रियप्रणालिकया, बहिः या इन्द्रियप्रणाली अस्ति, समागतम् अर्थोपरागम् अर्थस्य आकारं सहकारिकारणत्वेन अपेक्षते। व्यतिरिक्तस्य अर्थस्य सम्बन्धाभावात् गृहीतुं शक्यत्वात्। अन्यथा मध्ये अन्तरायम् अस्ति, बहिर्विद्यमानस्य अर्थस्य सम्बन्धेव नास्ति, कथं गृहीतुं शक्यम्? तस्मात् बहिर्विद्यमानस्य व्यतिरिक्तस्य अर्थात् चित्तात् व्यतिरिक्तस्य अर्थस्य सम्बन्धाभावात् ग्रहणं न शक्यते। ततश्च येनैव अर्थेन सह स्वरूपोपरागः कृतः तमेव अर्थं तज्ज्ञानं व्यवहारयोग्यतां नयति।
ततः सोऽर्थः ज्ञातः इत्युच्यते। अर्थात् येन अर्थेन सह इन्द्रिय चित्तस्य स्वरूपोपरागः जातः ते तमेव अर्थं तज्ज्ञानं जनयति। तज्ज्ञानं व्यवहारयोग्यतां जनयति। अर्थात् व्यवहारयोग्यता नाम अयमर्थः मया गृहीतः इति व्यवहारयोग्यत्वं तदैव भवति यावत्पर्यन्तम् उपरागः न भवति। उपरागः न भवति चेत् तावत्पर्यन्तं व्यवहारयोग्यत्वं न भवति। एवञ्च यदा च उपरागः जातः अर्थात् इन्द्रियद्वारा अर्थाकारस्य समर्पणम् उपरागः। इन्द्रियद्वारा बाह्यस्य अर्थस्य आकारसमर्पणं चित्ते, स एव चित्ते अर्थोपरागः। तदा यस्य अर्थस्य उपरागः जातः तद्विषयकं ज्ञानं चित्ते जायते। तदा सोऽर्थः मया ज्ञातः इति मया अनुभूयते। येन च आकारः न समर्पितः, येन इन्द्रियेण आकारः न समर्पितः सः न ज्ञातः इति व्यवह्रियते। यस्मिंश्च अनुभूते अर्थे सादृश्यादिः अर्थः संस्कारमुद्बोधयन् सहकारिताम् उत्प्रतिपद्यते तस्मिन्नेव अर्थे स्मृतिर्जायते। स्मृतिः कथं जायते इत्युक्ते पूर्वं कश्चित् अनुभूतः अर्थः तत्सदृशः अर्थः कदाचित् दृष्टः, तदानीं तेन संस्कारः प्रतिबुद्धः। यदा च संस्कारः बाह्यसदृशार्थ आकारस्य उपरागः यावत्पर्यन्तं न जातः तावत्पर्यन्तं संस्कारः न उद्बुद्धः। संस्कारोद्बोधः यावत्पर्यन्तं न जातः तावत्पर्यन्तं तस्मिन् अर्थे स्मृतिर्न जायते। यदा च संस्कारः उद्बुद्धः तदानीं स्मृतिर्जायते। न सर्वत्र इति ज्ञानं नापि स्मृतिः इति न कश्चित्। एवञ्च इदानीं सर्वदा सर्वं गृह्येत इति नास्ति। यदा यदा यस्य अर्थस्य उपरागः चित्ते जायते तदा तदा तस्य अर्थस्य ग्रहणम्। यदा यदा यस्य अर्थस्य उपरागः चित्ते जायते तदा तदा तत्संस्कारोद्बोधकारणात् तत्स्मृतिः इत्येवं सर्वस्य सर्वदा स्मरणं नास्ति, सर्वस्य सर्वदा ग्रहणमपि नास्ति। यद्यपि ग्रहणस्वभावं प्रकाशकं भवति चित्तं यावत्पर्यन्तम् अर्थोपरागः न जातः तावत्पर्यन्तं तस्य ग्रहणं न भवति, तदर्थग्रहणचित्वृत्तिः न भवति इति तात्पर्यम्। एवञ्च सूत्रं पठामः। अर्थोपरागापेक्षित्वात् अर्थोपरागापेक्षित्वात् चित्तस्य वस्तु ज्ञातम् अज्ञातं च। उपरागः यदा भवति तदानीं ज्ञातम्, अर्थोपरागः नास्ति चेत् अज्ञातम्। उपरागः नाम इन्द्रियद्वारा बाह्यार्थस्य आकारस्य चित्ते समर्पणम्, चित्तसम्बन्धः इत्यर्थः। उपरागो नाम अर्थस्य चित्तसम्बन्धः इत्यर्थः, इन्द्रियद्वारा भवति। एवञ्च इतः परम् अन्यः एकः प्रश्नः। यद्देवं प्रमातापि पुरुषः यस्मिन् काले नीलं वेदयते ततस्मिन् काले पीतम्, अतः चित्तसत्तस्यापि कदाचित् गृहीतरूपत्वाद् आकारग्रहणे परिणामित्वं प्राप्तम् इत्याशङ्कां परिहर्तुम्। किमुक्तं भवद्भिः? चित्तं प्रकाशकम् इत्युक्तं। बुद्धिः, चित्तं नाम अन्तःकरणं, बुद्धिः सर्वमेकमेव। तत् प्रकाशकं बाह्यार्थं प्रकाशयति इत्युक्तम्। बाह्यः अर्थः प्रकाश्यः अर्थात् ग्राह्यः विषयः, विषयं प्रकाशयति चित्तम्, एतावत्पर्यन्तम् उक्तम्। परन्तु चित्तं सर्वदा न प्रकाशयति इति सत्यम्, अङ्गीकृतं भवति। यदा यदा अर्थोपरागः इन्द्रियद्वारा भवति तदा तदा चित्ते तादृशी वृत्तिर्जायते। तर्हि इदानीं किम् उक्तं? नीलमिति चित्तवृत्तिः चित्ते कदा जायते? यदा बाह्यनीलार्थस्य उपरागः चित्ते यदा जायते तदानीं नीलम् इत्याकारक नीलादिवृत्तिः चित्ते जायते। तदा अन्तः विद्यमानः प्रमातापि पुरुषः तस्मिन्नेव काले तादृश नीलरूपचित्तवृत्तिं गृह्णन् नीलं वेदयते, नीलं गृह्णाति, नीलं वेदयते अर्थात् नीलम् अनुभवति।
नीलानुभवः कथं जायते पुरुषस्य? सः वस्तुतः नीलं पदार्थं न पश्यति। पश्यन्तु, पुरुषः नीलं पदार्थं न पश्यति, अपि तु पुरुषः किं पश्यति? नीलवृत्तिं पश्यति, चित्तवृत्तिं, नीलरूपां चित्तवृत्तिं पश्यति। तादृश चित्तवृत्तिं पश्यन् ओ अत्र नीलः अस्ति इति गृह्णाति। चित्तं किं करोति? बाह्यार्थं गृह्णाति। कथं बाह्यार्थं गृह्णाति? इन्द्रियद्वारा तस्य आकारस्य यदा उपरागः चित्ते जातः तदा आकारेण चित्तं परिणमति। तदाकारेण परिणतम् अर्थात बाह्यार्थाकारेण परिणतं चित्तं पश्यति ज्ञाता पुरुषः। अर्थं न पश्यति, अपि तु अर्थाकारेण परिणतां चित्तवृत्तिं पश्यति। तदानीं ओ मया नीलं गृहीतम् इति गृह्णाति। इदानीं प्रश्नः, प्रमाता पुरुष तर्हि किं किं जातं? बाह्यार्थः केन गृहीतः? चित्तवृत्त्या गृहीतः। तादृशचित्तवृत्तिं कः पश्यति? पुरुषः पश्यति इति स्थितिः। इदानीं प्रश्नः, प्रमाता पुरुषः यस्मिन् काले नीलं पश्यति तस्मिन् काले पीतं न पश्यति। किमर्थम् इत्युक्ते चित्तवृत्तिः नीलरूपेण अस्ति, पीतरूपेण नास्ति। तस्मात् नीलं पश्यति, पीतं न पश्यति। यदा पीतं पश्यति तदा नीलं न पश्यति। एवमस्ति स्थितिः। तदा अयं प्रश्नः, चित्तसत्त्वस्यापि कदाचित् गृहीतरूपत्वात् आकारग्रहणे परिणामित्वं प्राप्तम्। पुरुषस्यापि परिणामित्वं प्राप्तम्। किमर्थम्? यथा नीलोपरागकाले चित्ते नीलवृत्तिः जाता, नीलपरिणामित्वं जातं, तथा गृहीतरूपत्वात् तथैव यथा चित्तं गृह्णाति बाह्यमर्थं तथा चित्तवृत्तिं गृह्णाति पुरुषः। तथैव प्रक्रिया अङ्गीकर्तव्या। तर्हि चित्तवृत्ति ग्राहकरूपः पुरुषः अपि परिणामी स्यात्। इदानीं यथा सोऽपि नीलरूपेण परिणमते, यदि नीलरूपेण न परिणमते तर्हि तत् आकारग्रहणशक्तिः कथं भवति? तथा आकारग्रहणे तस्यापि परिणामित्वं स्यात्, नीलाकारग्रहणे तस्यापि परिणामित्वं स्यात्। एवञ्च चित्तसत्त्वस्यापि कदाचित् चित्तसत्त्वस्यापि गृहीतृत्वात् आकारग्रहणे अङ्गीकृते तस्यापि परिणामित्वम् अङ्गीकृतं स्यात्। यथा चित्तं परिणमते तथा पुरुषः अपि परिणमते, चित् नीलादिरूपेण परिणमते इति अङ्गीकारः भवद्भिः कर्तव्यः इति आशङ्कायाः मूलम्। प्रमाता पुरुषः स्मृतिः इत्यनयोः भेदः। स्मृतिरन्या। स्मृतिस्तावत् चित्तस्यैव वृत्तिविशेषः। चित्तं कदाचित् चित्तं नीलादिवस्तु गृह्णाति, अर्थात् यदा साक्षात् करोति, यदा साक्षात् नीलादिवस्तु पुरस्तादस्ति तदानीम् इन्द्रियद्वारा नीलं गृहीत्वा चित्तवृत्तिः नीलरूपेण यदा परिणमते सः साक्षात्कारः इत्युच्यते, अनुभवः इत्युच्यते। यदा च इदानीम् नीलानुभवः नास्ति, नीलवर्णः न दृष्टः, परन्तु नीलवर्णं द्वितीयद्युः अहं स्मरामि, तदानीं स्मृतिर्जायते। स्मृतिः कस्य जायते? चित्तस्यैव। चित्ते यः पूर्वानुभूतवस्तुनः संस्कारः अस्ति तादृशसंस्कारस्य उद्बोधकारणेन स्मृतिरूपा चित्तवृत्तिर्जायते, सा स्मृतिरित्युच्यते। अनुभववशात् संस्कारबलात् चित्तवृत्तिः यदा स्मृतिरूपेण परिणमते सा स्मृतिः इत्युच्यते। नीलवर्णा स्मृतिः सा द्वितीयद्युः नीलवर्णा स्मृतिर्जायते। परन्तु पुरुषः भिन्नः। पुरुषः स्मृतिमपि पश्यति, नीलादिरूपेण परिणताम् अनुभवाकारां वृत्तिमपि पश्यति। एवञ्च सः केवलं द्रष्टा। चित्तेषु स्मृतिपरिणामाः अपि जायन्ते, एवम् अनुभवपरिणामाः अपि जायन्ते। तदुभयं पश्यति द्रष्टा पुरुषः, सः अन्य एव, सः चेतनः इत्युच्यते। इत्ययं भेदः। एवञ्च प्रश्नः अवगतः खलु?
यथा चित्ते परिणामः तथा इदानीं पुरुषे परिणामः स्वीकर्तव्यः। यथा बाह्यार्थः नीलः, नीलं गृह्णाति चित्तं, चित्तं नीलाकारेण परिणमते, तादृशं चित्तं पश्यति, चित्तवृत्तिं पश्यति पुरुषः, सोऽपि इदानीं नीलं गूयते इति। तर्हि नीलं गृह्णाति चेत्, नीलाकारं गृहीतवान्, तर्हि परिणामित्वं नास्ति, कथं गृह्णाति इति प्रश्नः। तदा कथयति सदा ज्ञाताश्चित्तवृत्तयः तत्प्रभोः पुरुषस्य अपरिणामित्वात्। तत्प्रभोः, तत्प्रभोः नाम तद्गृहीतुः तद्द्रष्टुः पुरुषस्य अपरिणामित्वात्, पुरुषस्य अपरिणामित्वम् अङ्गीकर्तव्यमेव। किमर्थम्? पुरुषस्य अपरिणामित्वकारणादेव चित्तवृत्तयः ज्ञाताः भवन्ति, अन्यथा चित्तवृत्तयः ज्ञाताः न भवन्ति। इदानीं पश्यन्तु, आत्मा नास्ति इति चिन्तितं प्रथमं, पुरुषः कोऽपि नास्ति। बाह्यार्थः यदा इन्द्रियद्वारा दृष्टाः, तदानीम् इन्द्रियाणि बाह्यार्थम् आकारम् अन्तः चित्ते समर्पयन्ति, चित्तं तदाकारेण परिणमति। इदानीं ज्ञानं कस्य भवति? चित्तस्य जातं। चित्तं तावत् चेतनः नास्ति, जडत्वात्, तस्य जडरूपत्वात् चित्तं चित्तं नीलाद्याकारेण परिणतं चित्तं कः पश्यति? द्रष्टुं कोऽपि अपेक्षितः, स पुरुषः अस्ति इति कर्तव्यं। स पुरुषः यदि परिणामी स्यात्, सोऽपि परिणामी स्यात्, क्षणक्षणं प्रतिक्षणं सः परिणामरूपेण भिद्यते चेत्, तर्हि चित्तस्य वृत्तयः, प्रतिक्षणं भिद्यमानाः चित्तस्य वृत्तयः केन गृह्येरन्? किमर्थं? सोऽपि परिणामी, सोऽपि प्रतिक्षणं भिद्यते, चित्तस्य वृत्तिः केन वा गृह्येरन्? वृत्तयः। तस्मात् चित्तस्य वृत्तयः सर्वदा ज्ञाताः इति केनचित् ज्ञाताः इति अङ्गीकर्तव्यं चेत् स तु स्थिरः भवेत्, अपरिणामी भवेत्। तस्य अपरिणामित्वाभावे चित्तवृत्तयः केनचित् सदा गृहीताः ज्ञाताः भवन्ति इति वक्तव्यं न शक्यते। चित्तवृत्तयः सदा तु ज्ञाताः सन्ति, तस्य अपरिणामित्वकारणादेव। अस्तु, चित्तवृत्तयः सदा न ज्ञाताः, किन्तेन? चित्तवृत्तिग्रहणार्थम् अन्या चित्तवृत्तिः अस्माभिः अङ्गीक्रियते। एकः पुरुषान् अङ्गीक्रियते अस्माभिः, अपरिणामी पुरुषान् अङ्गीक्रियते। एकां चित्तवृत्तिं ग्रहीतुम् अपरा चित्तवृत्तिः, अपरां चित्तवृत्तिं गृह्णातुं पुनः अपरा चित्तवृत्तिः इत्येवञ्चित् अनवस्था नास्ति। अनवस्था परिहारः अस्माभिः कृते स्वमेव चित्तं स्वमेव गृह्णाति। यथा चित्तवृत्तिः यथा बाह्यं वस्तु गृह्णाति, नीलाद्याकारं वस्तु गृह्णाति, इदं नीलमिति, तथा स्वमपि गृह्णाति। अहं नीलं गृह्णामि इति स्वमपि गृह्णाति। स्वप्रकाशकं यथा अर्थप्रकाशकं चित्तं तथा तत् स्वप्रकाशकम् इत्यप्यङ्गीक्रियते इति चेत् तर्हि तत् न सम्भवति इति अग्रे उच्यते। एवञ्च चित्तं स्वप्रकाशकं न भवति, तस्य कारणम् अग्रे उच्यते अग्रिमे सूत्रे। चित्तवृत्तीनां निरन्तरम् एका चित्तवृत्तिः अपरं गृह्णाति इति वक्तुं न शक्यते अनवस्थाकारणतः। तर्हि स्वप्रकाशकमपि नास्ति चित्तम्, अनवस्थाकारणतः नानाचित्तवृत्तयः अपि एकैकां चित्तवृत्तिं गृह्णाति इति वक्तुं न शक्यते। तर्हि चित्तवृत्तयस्तु गृहीताः केनचित्। यदि सोऽपि परिणामी स्यात् तर्हि तस्य परिणामे चित्तवृत्तिग्रहणं कः कुर्यात् इति प्रश्नः भवति इत्यतः तस्य अपरिणामित्वकारणादेव चित्तवृत्तीनां सर्वदा ग्रहणम् इति निरोढुं शक्यते। तस्मात् तस्य परिणामो नास्ति इति सिद्धान्तः दर्शितः। याः एताः चित्तस्य प्रमाणविपर्ययादिरूपाः वृत्तयः ताः तत्प्रभोः चित्तस्य गृहीतुः पुरुषस्य, अर्थात् चित्तं यः गृह्णाति सः पुरुषः, तस्य सर्वदा सर्वकालमेव ज्ञाताः ज्ञेयाः भवन्ति। तस्य चिद्रूपतया अपरिणामित्वात् परिणामित्वाभावात्। किमर्थं? चिद्रूपतया तस्य परिणामित्वाभावकारणेनैव सर्वदा गृह्यन्ते ते। यद्यसौ परिणामी स्यात्, अयं पुरुषः अपि यदि परिणामी स्यात्, चित्तवत् सौपि परिणामी स्यात्, प्रतिक्षणं परिणामं पश्यन् गृह्णन् अपरां रूपं गृह्णाति, तदा
परिणामस्य कदाचित्वात् परिणामः तावत् नित्यं न भवति, कदाचित् भवति कदाचित् न भवति। तासां चित्तवृत्तीनां सदा ज्ञातत्वं नोपपद्येत। अर्थात् अयं तर्कः पुरुषः अपरिणामी चित्तवृत्तीनां सदा गृहीतत्वात्। चित्तवृत्तीनां सदा गृहीतत्वान् तावत् सिद्धम्। यदि सदा गृहीतत्वम् अङ्गीकर्तव्यं सदा चित् पुरुषः अस्ति इति अङ्गीकर्तव्यम्। यदि सदा पुरुषः अस्ति नित्यः तर्हि तस्य अपरिणामित्वम् अङ्गीकर्तव्यम्। यदि परिणामः तर्हि पुरुषस्य नित्यत्वं न स्यात्। यदि पुरुषस्य नित्यत्वं न स्यात् तर्हि चित्तवृत्तीनां सदा गृहीतत्वं न स्यात्। एवञ्च चित्तवृत्तीनां सदा गृहीतत्वम् अस्ति, तस्मात् द्रष्टा पुरुषः अपरिणामी स्यात् इति रूपेण तर्केण पुरुषस्य अपरिणामित्व कारणादेव सदा ज्ञातत्वम् अस्ति, तस्मात् पुरुषः अपरिणामी। अयमर्थः। पुरुषस्य चिद्रूपस्य सदैव अधिष्ठातृत्वेन व्यवस्थितस्य यदन्तरङ्गं निर्मलं सत्त्वं तस्यापि सदैव अवस्थितत्वात् येन अर्थेन उपरक्तं भवति। उभयं सदा अस्ति, चित्तमपि अस्ति पुरुषोऽपि अस्ति। येन अर्थेन उपरक्तं भवति तथाविधस्य अर्थस्य सदैव चिच्छाया संक्रान्तिः संक्रान्तिसद्भावः तस्यां सत्यां सिद्धं ज्ञातृत्वं न कदाचित् काचित् परिणामित्व आशंका। एवञ्च कथं भवति इत्युक्ते यदा अर्थोपरागः चित्ते जातः तदानीं चित्तं परिणमते, यदा अर्थाकारेण परिणमते तादृशम् अर्थाकारेण परिणतं चित्तं पुरुषः पश्यति, तदा सिद्धं तस्य ज्ञातृत्वम्। यदा च चित्ते परिणामः न जातः तदानीं तस्य ज्ञातृत्वं नास्ति, परिणामित्वं तथा पुरुषस्य नास्ति। सः केवलं द्रष्टा तिष्ठति परन्तु नीलं न पश्यति, अन्यत् किमपि पश्यति। एवञ्च स तु सर्वदा पश्यति परन्तु नीलादिकं भिन्नं परिणामित्वेन भिन्नं भिन्नं दृश्यते चित्तपरिणामभेदात्। एवञ्च आत्मनः परिणामित्वं नास्ति, अपरिणामित्वम् अङ्गीकृतम्। अत एव प्रकृतिः पुरुषः इति तत्त्वद्वयम्। प्रकृतौ परिणामः अङ्गीकृतः, पुरुषे परिणामः। पुरुषस्तु अविकारः, पुष्करपलाशवन् निर्लेपः इति योगसिद्धान्तः, साङ्ख्यसिद्धान्तोऽपि। एवं पुरुषस्य अपरिणामित्वं प्रतिपादितम्। ननु चित्तमेव यदि सत्त्वोत्कर्षात् प्रकाशकं तदा स्वपर प्रकाशरूपत्वात् आत्मानमर्थं च प्रकाशयति इति तावदेव व्यवहारसमाप्तिः किं गृहीत्रन्तरेण इत्याशंका उपनयति। इदानीं पूर्वं यथा मया उक्तं स एव प्रश्नः कृतः, मया समाधानरूपेण उक्तं। चित्तग्रहणार्थं भवन्तः पुरुषान्तरं किमर्थम् अङ्गीकुर्वन्ति? चित्तं यथा अर्थं गृह्णाति तथा स्वात्मानमपि गृह्णाति। स्वपर प्रकाशरूपत्वं चित्तस्यैव अङ्गीक्रियते, स्वप्रकाशत्वम् अङ्गीक्रियते। यथा प्रकाशकत्वम् अर्थप्रकाशकत्वं चित्तस्य स्वप्रकाशकत्वमपि अङ्गीक्रियते। तेनैव सर्वं समाप्यते। किमर्थं भवद्भिः गृहीतरन्तर अङ्गीकारेण इति एतां शङ्काम् अपनेतुं काः न तत् स्वाभासं दृश्यत्वात्। तत् चित्तं न स्वाभासं स्वप्रकाशकं न भवति। किमर्थं? दृश्यत्वात्। चित्तं न स्वप्रकाशकं चित् दृश्यत्वात्। यद्यदृश्यं तत्तत् न स्वप्रकाशकं यथा घटः। एवञ्च घटः दृश्यः परिणामित्वात्। घटः अन्यस्य बलः परिणामः, तस्मात् परिणामित्वात् सः दृश्यः जडश्च। जडत्वादेव दृश्यत्वं। यद्दृश्यं तत्तु प्रकाशकं न भवति। पश्यन्तु, घटाद्यर्थः प्रकाशकः न भवति। तस्य प्रकाशनाय ज्ञानादिकम् अपेक्षते, प्रकाशादिकम् अपेक्षते। तस्मात् दृश्यत्वात् यथा घटः न प्रकाशकः तथा चित्तमपि दृश्यत्वात् न स्वप्रकाशकः। तच्चित्तं स्वाभासं स्वप्रकाशकं न भवति किन्तु पुरुषवेद्यमेव भवति। कुतः? दृश्यत्वात्। यत्किल दृश्यं तद्द्रष्टृतवेद्यं दृष्टं यथा घटादि। दृश्यं च चित्तं तस्मात् तदपि न स्वप्रकाशकं तद्दर्शनाय कश्चित् द्रष्टा अपेक्षितः। चित्तं अपि प्रकृतिधर्मित्वात्, प्रकृत्या निर्मितत्वात्, परिणामी रूपत्वात् तदपि जडमेव। जडत्वात् तस्य दृश्यत्वं, दृश्यत्वात् तस्य
स्वप्रकाशकत्वं न भवति, तस्य दर्शनाय अन्यः द्रष्टा अपेक्षितः, तस्मात् स्वप्रकाशकत्वं नाङ्गीक्रियते। एवञ्च प्रश्नः अत्र साध्याविशिष्टो हेतुः। किमर्थमित्युक्ते इदानीं किं प्रश्नं भवता स्वप्रकाशकं किमर्थं न स्यात्? तर्हि भवद्भिरुक्तं दृश्यत्वं दृश्यत्वात्। स्वप्रकाशकत्वस्य विरोधेन भवद्भिरुक्तं दृश्यत्वं। दृश्यत्वमेव पश्यन्तु, दृश्यत्वमेव असिद्धम्। चित्तस्य दृश्यत्वम् अस्ति चेदेव खलु भवद्भिः वक्तव्यं स्वप्रकाशकत्वं नास्ति इति। कथं तर्हि साध्याविशिष्टता? साध्य दृश्यत्वमेव चित्तस्य असिद्धम्। चित्तस्य प्रकाशकत्वम् अस्त्येव। अर्थप्रकाशकत्वं चित्तस्य अंगीकृतं। चित्तस्य प्रकाशकत्वं तु अस्ति, तस्मात् दृश्यत्वमेव नास्ति। चित्तप्रकाशकत्वं चित्तस्य प्रकाशकत्वम् अंगीकृतं। तर्हि चित्तं स्वप्रकाशं स्वप्रकाशत्वाभावात्, चित्तं न स्वप्रकाशं स्वप्रकाशत्वाभावात् इति दृष्टान्तः उक्तः इति हेतुः उक्तः भवति। भवद्भिः किमुक्तं? दृश्यत्वा इत्युक्तं। दृश्यत्वं तावत् असिद्धं, यतः घटादिवत् नास्ति चित्तं, प्रकाशकमिति अंगीकृतं भवद्भिः। अर्थप्रकाशकत्वम् अंगीकृतम्। अर्थप्रकाशकत्वेपि स्वप्रकाशत्वं न अंगीक्रियते चेत् तर्हि चित्तं न स्वप्रकाशम् अस्वप्रकाशत्वात् इति भवतां हेतुर्भवति। तत्तु साध्याविशिष्टत्वं। साध्यं हेतुश्च एकमेव। पर्वतः वह्निमान् वह्नेः, किं तेन? वह्निः एव न सिद्धः। यावत्पर्यन्तं वह्निरेव न सिद्धः तावत्पर्यन्तं वह्निमान् इति कथम्? तस्मात् अत्र दृश्यत्वमेव चित्ते न सिद्धम्। साध्याविशिष्टत्वं हेतोः भवति। किंच स्वबुद्धि संवेदनद्वारेण हिताहित प्राप्ति परिहार रूपाः वृत्तयः दृश्यन्ते। स्वबुद्धि संवेदनद्वारेण तथा हि क्रुद्धोऽहं भीतोऽहं अत्र मे रागः इत्येवमाद्याः संवित् बुद्धेः असंवेदने नोपपद्यते इत्याशंकाम् अपनेतुमाह एकसमये च उभयानवधारणम्। किमपि कोऽपि दोषः अस्ति? एकनिमिषम्, अत्र कोऽपि दोषः? सम्यगेव। एवञ्च इदानीं प्रश्नः अग्रे तत् न स्वप्रकाशकम् इति भवद्भिरुक्तं। दृश्यत्वमेव असिद्धम् इति अस्माकं प्रश्नः। तथा हि किमर्थम् इत्युक्ते क्रुद्धोऽहं भीतोऽहम् अत्र मे रागः इत्येवमाद्या संवित् या भवति, चित्तसंवित् चित्तवृत्तिः, बुद्धेः असंवेदने अहं बुद्धिं न जानामि चेत् तर्हि अहम् अहं भीतः, अहं रागवान्, अहं क्रुद्धः इति कथं गृह्यते? बुद्धिरेव खलु अहं, बुद्धिरेव खलु अहं भवति। तर्हि अहं क्रुद्धः इत्यत्र क्रुद्धः इति क्रोधः अपि चित्तवृत्तिः। अहम् इति अहमित्याकार आकारा संविदपि बुद्धिरेव। तर्हि यदि अहं न गृह्यते तर्हि क्रुद्धः अहम् इति कथं ग्रहणं? क्रुद्धोऽहम् इति ग्रहणं सर्वेषाम् अस्ति। तस्मात् बुद्धेरसंवेदने क्रुद्धोऽहं भीतोऽहम् अत्र मे रागः इत्याद्या संवित् नोपपद्यते इत्याशंकाम् अपनेतुमाह एकसमये च उभयानवधारणम्। सत्यम्, अस्माकम् अहं क्रुद्धः, अहं भीतः, अहम् एवम्, अहं रागी इत्यादयः संवितः जायन्ते। तत्र
अहम इत्यर्थस्यापि अहमर्थस्यापि ग्रहणम् अपेक्षितम्। एवं क्रोधादीनां चित्तवृत्तीनामपि ग्रहणम् अपेक्षितम्। उभयम् अपेक्षितम्। परन्तु बाह्यार्थस्यापि ग्रहणम् अपेक्षितम् घटादीनाम्। अत्र मे राग, अत्र घटे मे रागः, अयं घटः नीलः, नीले घटे मे रागः, अर्थात नीलः घटः अपि ज्ञातव्यः बाह्यः। तदनन्तरं मम इति बुद्धेरपि ग्रहणं स्यात्, अहङ्कारस्यापि ग्रहणं स्यात्, घटः नीलः इति चित्तवृत्तेरपि ग्रहणं स्यात्। एवञ्च बाह्यार्थस्य चित्तवृत्तेः ग्रहणं, मम इति अहङ्कारस्यापि ग्रहणम् इति मिलित्वा बहूनामर्थानां ग्रहणं तत्र अङ्गीकर्तव्यमेव। परन्तु इदानीं भागद्वयं क्रियताम्। बाह्यः अर्थः एकः, आन्तरः अर्थः एकः। उभयोः ग्रहणम् अपेक्षितम् अस्ति। तत्र उभयविध ग्रहणाय उभयविध व्यापारः अपेक्षितः। अर्थात् बाह्यार्थग्रहणमिति एकः व्यापारः, बुद्धिरूपस्य अर्थस्य अहङ्काररूपस्य अर्थस्य ग्रहणमित्यपरः। उभयोरपि व्यापारयोः एकनिष्ठत्वं न भवति, भिन्ननिष्ठत्वं स्यात्, अन्यथा विरुद्धं स्यात्। अयं विरोधः, परस्परं विरुध्येते। युगपत् व्यापारद्वयम् एकेन कर्त्रा कर्तुं न शक्यते। यथा कर्ता गच्छति प्रत्यागच्छति इत्युभयं न शक्यते। यद्वा गच्छति इति वक्तव्यम् अथवा प्रत्यागच्छति इति वक्तव्यम्। एकस्मिन्नेव क्षणे एक एव कर्ता गच्छति प्रतिगच्छति अपि इति वक्तुं न शक्यते। एकस्मिन्नेव क्षणे एकः कर्ता स्वपिति सञ्चरति इति उभयं न शक्यते। एकं स्यात्। तस्मात् व्यापारस्य द्वयस्य अर्थप्रत्यक्षकाले अर्थग्रहणं स्यात्, अहमिति इत्याकारस्य वा ग्रहणं स्यात्। उभयग्रहणं युगपत् भवति इति वक्तुं न शक्यते। विरुद्धयोः व्यापारयोः युगपत्सम्भवो नास्ति। अस्तु, युगपत्सम्भवः न भवति इति चेत् तर्हि कालान्तरे भवतु इति कालान्तरेपि भवितुं नार्हति। किमर्थम् इत्युक्ते यत् फलं जायते तत्तु अर्थनिष्ठत्वेन अन्यनिष्ठत्वेन गृह्यते। यथा कर्ता इदानीं गच्छति कश्चित्, यदा गच्छति कुत्र गच्छति? ग्रामं गच्छति। तर्हि फलं कुत्र अस्ति? ग्रामे अस्ति। एवञ्च अन्यनिष्ठत्वमपि कर्तुरपेक्षया अन्यस्मिन् पदार्थे क्रियायाः फलं दृश्यते। कर्तृभिन्ने अर्थे क्रियायाः फलं भवति, तस्यैव कर्मत्वम् इति सिद्धान्तः। एवमेव पश्यन्तु, यदा अन्नं भक्षयति, कः भक्षयति? बालः भक्षयति। किं भक्षयति? अन्नं भक्षयति। अन्नं कर्म। एवञ्च क्रियायाः कर्म कर्तुः अन्यदेव भवति, न तु कर्ता एव क्रियायाः कर्म भवति। स्वम् आत्मानमेव भक्षयति इति वक्तुं न शक्यते। स्वं देवदत्तः ग्रामं गच्छति, परन्तु देवदत्तः स्वमेव गच्छति इति वक्तुं न शक्यते। देवदत्तः अन्नं भक्षयति, देवदत्तः स्वमेव भक्षयति इति वक्तुं न शक्यते। एवञ्च कर्तृकर्मणोः विरोधः तावत् अस्ति। एकस्मिन्नेव पुरुषे विरुद्धव्यापारद्वयमपि न शक्यते। कदाचित् व्यापारद्वयस्य सत्त्वेपि तस्य फलं तावत् अन्यस्मिन्नेव जायते, स्वस्मिन्नेव जायते इति वक्तुं न शक्यते। एतस्मात् उभयकारणात् चित्तम् अर्थं गृह्णाति इति वक्तुं शक्यते। नीलाद्याकारं बाह्यमर्थं, परन्तु स्वमपि गृह्णाति इति वक्तुं न शक्यते। चित्तम् अर्थं गृह्णाति, स्वमपि गृह्णाति, उभय व्यापारद्वयम् अङ्गीकर्तुं शक्यते। अथवा चित्तं यदा स्वं गृह्णाति तर्हि केवलम् अर्थं बाह्यं गृह्णाति, न तु स्वं गृह्णाति इति वक्तुं शक्यते। एतस्मात् कारणात् चित्तस्य ग्रहणाय अन्येव अपेक्षितः द्रष्टा, न तु स्वयं चित्तं द्रष्टुं न शक्नोति। एकसमये च उभय अनवधारणम्, एकसमये एकस्मिन्नेव काले उभयस्य व्यापारस्य उभयस्य फलस्य च अनवधारणं निर्धारणं कर्तुं न शक्यते। तस्मात् अर्थनिष्ठमेव फलं न स्वनिष्ठम्। अन्ततो गत्वा अर्थनिष्ठमेव भवति, न स्वनिष्ठं भवति इति स्वप्रकाशकत्वं चित्तस्य न भवति। अर्थात् अर्थप्रकाशकत्वं चित्तस्य अङ्गीकुर्मः,
स्वप्रकाशकत्वं नाङ्गीकुर्मः। एवञ्च अहमित्याकारस्य चित्तवृत्तेः ग्रहणाय अन्यः द्रष्टा कश्चित् अपेक्षितः। स्वमेव स्वं गृह्णाति इति वक्तुं न शक्यते। एवञ्च नीलाद्यर्थं गृह्णाति चित्तवृत्तिः। अहमिति चित्तवृत्तिं नीलाद्याकारां चित्तवृत्तिम् अहमित्याकारां च चित्तवृत्तिम् आत्मा पश्यति इत्येवम् आत्मनः द्रष्टृत्वेन अङ्गीकरणम् अपेक्षितम्। मा भूत् बुद्धेः स्वयं ग्रहणं। बुद्धिः स्वमेव न गृह्णाति, अपितु बुद्ध्यन्तरेण गृह्यते इति कथयामः। एका बुद्धिः बुद्ध्यन्तरेण गृह्यते, सा बुद्धिः बुद्ध्यन्तरेण गृह्यते, सा च बुद्धिः बुद्ध्यन्तरेण गृह्यते इति वयं क्रमशः अङ्गीकुर्मः इति चेत् तर्हि चित्तान्तरदृश्ये बुद्धिबुद्धेः अतिप्रसङ्गः। अतिप्रसङ्गः नाम अनवस्था। एका बुद्धिः अपरां बुद्धिं गृह्णाति, तां बुद्धिम् अपरां, तां बुद्धिम् अपराम् इत्येवं क्रमेण अनवस्थानात् अनवस्था कदापि अर्थग्रहणमेव न भवति। यदि हि बुद्धिः बुद्ध्यन्तरेण वेद्यते तदा सापि बुद्धिः स्वयम् अबुद्धा बुद्ध्यन्तरं प्रकाशयितुम् असमर्था, तस्याः ग्राहकं बुद्ध्यन्तरं कल्पनीयं, तस्याप्यन्यत् इत्यनवस्थानात् पुरुषान्तरेण अर्थप्रतीतिर्न स्यात्। कदापि अर्थप्रतीतिरेव न स्यात्। न हि प्रतीतवद् अप्रतीतायाम् अर्थः प्रतीतो भवति। यथा प्रतीत कोऽपि दोषः अस्ति? प्रतीतौ अप्रतीतायाम् अर्थः प्रतीतौ प्रतीता इति स्यात् तदेव तत् न हि अप्रतीतायाम् अर्थः प्रतीतो भवति। न हि प्रतीतौ अप्रतीतायां सम्यक्। कदाचित् बुद्धिः प्रतिरुद्धा भवति, कुत्रचित् दुष्टं किमपि अस्ति अत्र इति झटिति बुद्धिः अप्रतिबुद्धा भवति। प्रतीतवप्रतीतायां न, प्रतीतावप्रतीतायां। प्रतीतौ अर्थात बुद्धौ अप्रतीतायां बुद्धेः ग्रहणं न भवति चेत् तदा अर्थः न हि प्रतीतो भवति, अर्थस्य ग्रहणमेव न भवति। एवञ्च अर्थं गृह्णाति बुद्धिः, बुद्धिं गृह्णाति पुरुषः, तदानीम् अर्थः गृहीतः इति भवति। अर्थं गृह्णाति बुद्धिः, बुद्धिं कोऽपि न गृह्णाति, तदानीम् अर्थस्य ग्रहणमेव कदापि कदापि न स्यात्। तस्मात् अर्थग्रहणाय कुत्रचित् बुद्धेः ग्रहणार्थं द्रष्टा कश्चित् अपेक्षितः। बुद्धिरेव बुद्ध्यन्तरेण गृह्यते इति वक्तुं न शक्यते। अनवस्था कारणं स्मृतिसङ्करश्च प्राप्नोति। पश्यन्तु, अन्य अपरा अत्यन्तं प्रबला युक्तिः इयं। कथं प्रबला युक्तिः इत्युक्ते एका बुद्धिः अपरां बुद्धिं गृह्णाति, सा बुद्धिः अपरां बुद्धिं गृह्णाति, सा बुद्धिः अपरां बुद्धिं गृह्णाति इत्येवं क्रमेण बुद्धिग्रहणं निरन्तरं प्रवहति। अनवस्था अस्ति खलु, कदापि एषा परम्परा न नश्यति। अस्मिन् क्षणे एकः अर्थः गृहीतश्चेत् तस्य बुद्धेः ग्रहणाय निरन्तरं बुद्धयः उत्पन्नाः जायमानाः सन्ति मनसि, निरन्तरं, कदापि न तिष्ठति। अनन्तरम् अग्रिमं क्षणे अपरा बुद्धिः अपरः पदार्थः गृहीतः, तस्य ग्रहणाय निरन्तरं बुद्धयः जायमानाः सन्ति। उदाहरणं स्वीकृतं, मया आम्रफलस्य रूपं गृहीतं, रूपस्य रूपग्रहणात्मिका बुद्धिः काचित् जाता, तद्ग्रहणाय अपरा बुद्धिः, तद्ग्रहणाय अपरा बुद्धिः, तद्ग्रहणाय अपरा बुद्धिः, बुद्धि परम्परा प्रवर्तते। चक्रवत् चलन्ती एव परम्परा अस्ति। तस्मिन्नेव अग्रिमे क्षणे रसः मया गृहीतः, ग्राहित्री या बुद्धिः, तद्ग्रहणाय अपरा बुद्धिः, तद्ग्रहणाय अपरा बुद्धिः, निरन्तरम् इदानीं परम्पराद्वयं चलति। एषा परंपरा कदापि न स्थगयति, न तिष्ठति। कुतः? एषा परंपरा निरन्तरा भवति। एवं निरन्तर परंपराद्वयं यदा अङ्गीक्रियते, बुद्धिपरम्पराद्वयं यदा अङ्गीक्रियते, तदानीम् एकः क्लेशः जायते। कः क्लेशः इत्युक्ते, एकस्मिन् अर्थे यदा स्मृतिः उत्पद्यते,
अनुभवः जातः, रसस्य अनुभवः जातः, रससंस्कारः जातः, बुद्धि अनुभवः जातः, बुद्धिसंस्कारः अपि जातः। इदानीं स्मृति रूपे रसस्मृतिः, रसे इयं रसे स्मृतिः, इयं रूपे स्मृतिः इति स्पष्टतया कस्यापि ज्ञानं न स्यात्। किमर्थम् इत्युक्ते बुद्धिजनितैः एतैः संस्कारैः तादृशबुद्धीनां निरन्तरं सोत्पद्यमानत्वात् बुद्धिजनितैः यदा यदा संस्कारैः युगपत् बह्व्यः स्मृतयः कल्प्यन्ते, युगपदेव बह्व्यः स्मृतयः जायन्ते, तदा बुद्धेः अपर्यवसानात् बुद्धिः कदापि न स्मर्यते। निरन्तरं नाना बुद्धिपरम्पराः चलन्ति, कया बुद्ध्या किं गृह्यते इत्येव न गृह्यते। तदानीं सर्वं सङ्करः भूत्वा संस्काराणां सङ्करकारणेन सङ्करेण का बुद्धिः, कीदृशी बुद्धिः, कस्मिन् विषये स्मृतिः, कस्मिन् विषये अनुभवः इत्येव न ज्ञायेत इति काचन आपत्तिः। निरन्तरम् एवं बुद्धौ एवं भवति खलु, कदाचित् यन्त्रं यदा लूप् मध्ये गच्छति, कंप्यूटर यन्त्रं लूप् मध्ये गच्छति, निरन्तरं तत्र बह्व्यः क्रियाः जायन्ते, निरन्तरं तत् लूप् मध्ये गच्छति चेत् किं कदा किं करोति इति न ज्ञायते। यन्त्रं कदाचित् मिस्बिहेवियर् कर्तुम् आरभ्यते खलु, तथा सङ्करः स्यात् इति। यदा यन्त्रस्य सङ्करस्य दोषः यः अस्ति, तादृशः दोषः तैरेव प्राचीनैः कल्पितः। तस्मात् बुद्धिग्रहणाय द्रष्टा कश्चित् अस्ति इति अङ्गीकर्तव्यं, स च अपरिणामी, तस्य परिणामः नास्ति, द्रष्टा अस्ति इति अङ्गीकर्तव्यम् इत्येतावता प्रबन्धेन 20तमं सूत्रं समाप्तम्। अत्र अद्यतनव्याख्यानं समापयामः। किन्तु पश्यति वदति इति व्यापारद्वयं तु भवति, तर्हि कथं सत्यं? पश्यति वदति इति व्यापारद्वयं भवति। पश्यति एकस्मिन् क्षणे, वदति इति अपरस्मिन् क्षणे, व्यापारद्वयं सम्भवति। तत् वृत्तयः अपि भिद्यन्ते। एकस्याः वृत्तेः एव वदति इति पश्यति इति व्यापारद्वयं नास्ति। यद्यपि द्रष्टा पुरुषः केवलं पश्यति, परन्तु तत्र बहिः यद् भवन्तः पश्यति वदति इति कथयन्ति, ते सर्वे व्यापारः चित्तवृत्तीनां व्यापारः, एकस्य व्यापारः नास्ति। तस्मात् कोऽपि क्लेशः नास्ति। इतोपि सन्देहः अस्ति वा? नमस्ते आचार्य। तत्र द्वासुपर्णा सयुजा सखाय इति ऋग्वेदे श्लोकः अस्ति खलु, मन्त्रः अस्ति। तादृशे पुरुषस्य चित्तेन सह सम्बन्धः अस्ति वा? यथा एक पक्षी पश्यति, अन्यत् पक्षी खादति। तत्र द्वासुपर्णा इत्यत्र तावत् एकं द्वैतपक्षे व्याख्यानं तावत् परमात्मनः एवं जीवात्मनश्च व्याख्यानं क्रियते, न तु बुद्धि जीवयोः, बुद्धिपुरुषयोः तत्र सम्बन्धः नास्ति। एकः जीवात्मा, अपरः परमात्मा, तत्र बुद्धिपुरुषयोः सम्बन्धः नास्ति। बुद्धिपुरुषयोः अर्थेपि व्याख्यानं न शक्यते इति न कथयामि, परन्तु तत्र द्वासुपर्णा सयुजा सखाया इत्यत्र व्याख्यानं यदस्ति जीवात्मपरमात्मनोः व्याख्यानम् उभयथापि। शाङ्करसिद्धान्तेपि मध्वसिद्धान्तेपि उभयदर्शनयोरपि जीवात्मपर एकत्र भेदः अङ्गीकृतः, अपरत्र भेदः नाङ्गीकृतः। केवलं बुद्धि उपाधिना गृहीतस्य आत्मनः जीवत्वं, जीवरूपेण स्थितस्य पक्षिणः, अनन्तरं परमात्मरूपेण स्थितस्य पक्षिणश्च तत्र सम्बन्धः इत्येव उभयोरपि व्याख्यानम्। एकस्मिन् मते तादृश व्यावृत्ति, तादृश भेदः कल्पितः इति, अपरस्मिन् मते तादृशो भेदः सत्य इति, अयमेव भेदः। तत्र बुद्धिपुरुषयोः बुद्धेः पक्षित्वं पुरुषस्य पक्षित्वम् इति न, अपि जीवस्य पक्षित्वं परमात्मनः पक्षित्वम् इति पक्षिद्वयं तत्र स्वीकृतम्।
अस्मिन् सन्दर्भे जीवात्मा परमात्मा उभयोरपि तत्र को भेदः अस्मिन् पुरुष प्रकृति तत् जीवात्मा कुत्र अस्ति परमात्मा अत्र तावत् परमात्मनः प्रवेशः एव नास्ति। साङ्ख्य वेद योगयोः मते साङ्ख्यानां योगिनां च मते द्रष्टा पुरुषः एव जीवः, परमात्मनः अत्र कोऽपि सम्बन्धः नास्ति। योग सिद्धान्ते सांख्य सिद्धान्ते परमात्मा तो ईश्वर एव नाङ्गीकृतः। ईश्वर सांख्ये ईश्वर एव नापेक्षितः। यदि कश्चित् सृष्टिं कर्तुं कश्चित् ईश्वरः अपेक्षितश्चेत् यद्यपि कर्त्री पुरुष प्रकृतिरेव, तस्मात् ईश्वरस्य अपेक्षा एव नास्ति, तथापि ईश्वरः अपेक्षितः इति सेश्वर सांख्याः अपि सन्ति केचन, योगिनः अपि सेश्वरः सन्ति केचन, परन्तु तादृश ईश्वरस्य कारणं किमस्ति? केवलं ध्यानकाले विषयीभूतः सन् अनुग्रहकारित्वमात्रं तस्य सामर्थ्यम्। अन्यः कोऽपि गुणः ईश्वरे नाङ्गीकृतः। तस्य प्रतिशरीरं तस्य सत्त्वं वा तस्य किमपि कार्यं तस्य नास्ति। एवं सृष्ट्यादि कर्तृत्वमपि तस्य कार्यं नास्ति। केवलं यदा सृष्टिरपि प्रकृत्या क्रियते, कर्माणि तत्र कारणानि, नियन्त्रणार्थं कोऽपि नापेक्षितः। ईश्वरः किमर्थम् अपेक्षितः इत्युक्ते केवलं प्रतिबन्धनिवृत्तिद्वारा योगकाले ध्यातः सन् प्रतिबन्धनिवृत्तिं करोति, अनुग्रहं कर्तुं कश्चित् अपेक्षितः, विषयरूपेण अपेक्षितः ध्यानस्य। तथा सेश्वरयोगिनः ईश्वरम् अङ्गीकुर्वन्ति, अन्यथा ईश्वर एव नाङ्गीकृतः। पुनश्च एकः प्रश्नः अस्ति, तत्र त्रिगुणात्मकं सर्वं जगत् इति व्याख्यातः ह्यः। अत्र चित्तं तत्र अस्ति वा? जडात्मक वस्तुनि चित्तं भवति वा? जडे वस्तुनि चित्तम् अस्ति वा इति वा? त्रिगुणात्मकं तु भवति इति व्याख्यातः। एवं चित्तं बुद्धिः अहङ्कारः रूपत्रयं भवति वा तत्र? वस्तुतः वेरी इंटरेस्टिंग क्वेश्चन। प्रकृतेः महत्तत्वस्य बुद्धिरिति नाम। बुद्धितत्वाद् अहङ्कारतत्वम्, अहमिति तस्य अनुभवः। अहङ्कारात् चित्तं दश इन्द्रियाणि च। अहङ्कारादेव साक्षात् तन्मात्राणि तन्मात्रेभ्यः भूतानि। तर्हि भूतवस्तुषु अपि अहङ्कारः एवं बुद्धितत्वं च अस्ति इत्येव अङ्गीकर्तव्यम्, अन्यथा बुद्धितत्वस्य परिणामाः भूतानि भवन्ति। परन्तु अत्र बुद्धिः इति व्यवहारः चित्तस्य, चित्तं तावत् भूतेषु नास्ति। अवगतं वा? चित्तं तावत् अहङ्कारात् निष्पन्नं दश इन्द्रियाणि इन्द्रियजातं चित्तमिति। तच्चित्तं प्रत्यात्मनियतम् एकैकं चित्तं भवति, तच्च भिन्नमेव। भूतेषु तस्य अनुगमः नास्ति। अर्थात् घटादीनां चित्तम् अस्ति इति वक्तुं न शक्यते। घटादीनां बुद्धिपरिणामित्वम् अङ्गीक्रियते। यथा चित्तस्य बुद्धिपरिणामित्वं, बुद्धिः नाम महत्तत्वं, महत्तत्वपरिणामित्वं परम्परया यथा चित्तस्य अस्ति तथा घटादीनामपि अस्ति। तयोः भेदः नास्ति। परन्तु बुद्धितत्वात् अर्थात् महत्तत्वात् अहङ्कारः, अहङ्कारात् चित्तं यदा जातं, सत्त्वपरिणामेन चित्तं जातं, तमः परिणामेन भूतानि जातानि। अयं भेदः। तस्मात् चित्ते कार्याणि भिद्यन्ते, भूतानां कार्याणि भिद्यन्ते। घटस्य चित्तं नास्ति, घटस्य बुद्धितत्वपरिणामित्वम् अस्ति। तस्मात् यथा चित्ते त्रिगुणाः तथा भूतेपि द्रव्यादि घटादिष्वपि त्रिगुणाः भवन्ति। धन्यवादः। कंप्यूटर तत्र कंट्रोलर कथयितुं शक्यते? इदानीं तस्य वृक्षः अवगतः खलु? तत्त्ववृक्षः अवगतः, कुत्र कुत्र किं गच्छति। धन्यवादः। नमस्कारः। धन्यवादः।